इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी स्वीयां केदारनाथ यात्रायां उक्तवान् यत् भारतस्य सफलता अधुना पुरातन मापदण्डेष् न आधारिता वर्तते। बिहार प्रदेशस्य गोपालगंज जनपदे पश्चिम चंपारण जनपदेष् च अनधिकृतेन विषयुक्त मदिरापानेन 39 जनाः मृत्युम् उपगताः सन्ति। देशे राष्ट्रव्यापि कोविड सूच्यौषधीकरणाभियाने 74,00,000+ कोविड सूच्यौषधानि जनेभ्यः प्रदत्तानि। भारतम् अफगानिस्तानम् अधिकृत्य अस्य मासस्य दशम दिनांके दिल्ली क्षेत्रीय सुरक्षावार्तायाः अध्यक्षतां करिष्यति। अपि च भारतीय अन्ताराष्ट्रिय फिल्म महोत्सवः गोवायां प्रचल्यमानस्य 52वें समारोहस्य पनोरमा खण्डे प्रदर्शनाय 25 चलचित्राणां घोषणाम् अकरोत्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। इदं संकटं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः अपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतस्य सफलता अधुना पुरातन मापदण्डेष् न आधारिता वर्तते। सः सबलम् उक्तवान् यत् भारतं स्वसैन्यबलानि आत्मनिर्भर कर्तुं प्रयतते। श्वः केदारनाथे विभिन्न विकास परियोजनानां आधारशिला संस्थाप्य अन्याः महत्वाधायी परियोजनाः च राष्ट्रं समर्प्य श्रीमोदी उक्तवान् यत् भारतीय दर्शने मानव कल्याणस्य भावना प्रमुखा वर्तते। अस्मिन् अवसरे एकां जनसभां सम्बोधयन् प्रधानमन्त्री भारतस्य आध्यात्मिक ऋषि परम्परां स्मरन् केदारनाथं प्रति आगमने प्रसन्नतां प्रकटितवान्। देशे राष्ट्रव्यापि कोविड सूच्यौषधीकरणाभियाने 74,00,000+ कोविड सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वास्थ्यमन्त्रालयः प्रोक्तवान् यत् 55,00,000+ कोविड सूच्यौषधानि गतासु 24 होरास् जनेभ्यः प्रदत्तानि। अपि च 12,000+ जनाः स्वस्थाः अभवन्। तत्रैव स्वस्थता प्रतिशतता 98.23% परिमिता संजाता। भारतीय अन्ताराष्ट्रिय फिल्म महोत्सवः गोवायां 52वें समारोहस्य पनोरमाखण्डे प्रदर्शनाय 25 चलचित्राणां घोषणाम् अकरोत्। अयं समारोहः अस्य मासस्य 20 दिनांकतः 28 दिनांकपर्यन्तं गोवा सर्वकारस्य सहयोगेन केन्द्रप्रशासनस्य सूचना प्रसारण मन्त्रालयाधीनं फिल्म समारोह निदेशालयस्य च सहयोगेन भविष्यति। बिहार प्रदेशस्य गोपालगंज जनपदे पश्चिम चंपारण जनपदेष् च अनधिकृतेन विषयुक्त मदिरापानेन 39 जनाः मृत्युं प्राप्ताः सन्ति। अवधेयं वर्तते यत् गोपाल जनपदस्य 17 जनानां तत्रैव पश्चिम चंपारणस्य च 12 जनानां च मृत्योः सूचना अस्ति। भारतम् अफगानिस्तानम् अधिकृत्य नवम्बर मासस्य दशम दिनांके दिल्ली क्षेत्रीय सुरक्षावार्तायाः अध्यक्षतां करिष्यति। उपवेशनमिदं NSA अर्थात् राष्ट्रिय सुरक्षा परामर्शक स्तरीयम् आयोजयिष्यते। अस्य सम्मेलनस्य अध्यक्षतां राष्ट्रिय सुरक्षा अभिकरणस्य अध्यक्षः अजीत डोभालः करिष्यति। इतः पूर्वमपि समानमेव मन्त्रणाद्वयम् ईराने अपि सम्पन्नम्। भारते एतत् सम्बद्धा तृतीय मन्त्रणा इतः प्राक् महामारी कारणेन नैव आयोजिता आसीत् इति वार्ताः।